श्रीशुक उवाच तथा ताभिर्वरस्त्रीभिरममाणो जनार्दनः दिनानि हतसापत्नः सुबहून्यत्यवासयत्। राजोवाच तासां 16,000 जनार्दनः तृप्तिं कथञ्चकारैको मानुषं देहमाश्रितः। श्रीशुक उवाच हन्तते कथयिष्यामि श्रोतॄणां विस्मयावहम् यथा चकार बह्वीनामेकस्तृप्तिं जनार्दनः नरकं निहतं श्रुत्वा तथोद्वाहं च योषिताम् कृष्णेनैकेन बह्वीनां तद्दिदृक्षुस्म नारदः चित्रं बतैतदेकेन वपुषा युगपत्पृथक् गृहेषु व्यष्टसाहस्रस्त्रिय एक उदावहत् इत्युत्सुको द्वारवतीं देवर्षिर्द्रष्टुमागमत् पुष्पितोपवनारामान् द्विजालिकुलनादिताम् उत्फुल्लेन्दीवराम्भोजकल्हारकुमुदोत्पलैः छुरितेषु सरस्सूच्यैः कूजितां हंससारसैः प्रासादलक्षैर्नवभिर्जुष्टां स्फाटिकराजतैः महामरकतप्रख्यैः स्वर्णरत्नपरिच्छदैः विभक्तरथ्यापथचत्वरापणैः शालासभाभिरुचिरां सुरालयैः संसिक्तमार्गाङ्कणवीथिगेहिनीं पतत्पताकाध्वजवारितातपाम् तस्यामन्तःपुरं श्रीमदर्चितं सर्वधिष्ण्यपैः हरे स्वकौशलं यत्र त्वष्ट्राकात्स्न्येन दर्शितम् तत्र 16 सद्मसहस्रैः समलङ्कृतम् विवेशैकतमं शौरेः पत्नीनां भवनं महत् विष्टब्धं विद्रुमस्तम्भैर्वैडूर्यफलकोत्तमैः इन्द्रनीलमयैः कुड्यैर्जालैर्मरकतोत्तमैः वितानैर्निर्मितैस्त्वष्ट्रा मुक्तादामविलम्बिभिः दान्तैरासनपर्यङ्कैर्मण्युत्तमपरिष्कृतैः दासीभिर्निष्ककण्ठीभिः सुवासोभिरलङ्कृतम् पुंभिः सकञ्चुकोष्णीषसुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिर्निरस्तध्वान्तं विचित्रवलभीषु शिखण्डिनोऽङ्ग नृत्यन्ति यत्र विहिता गरुधूपमक्षैर्निर्यान्तमीक्ष्य घनबुद्धय उन्नदन्तः तस्मिन् समानगुणरूपवयस्सु वेषदासी सहस्रयुतयानुसवं गृहिण्या विप्रोददर्शचमरव्यजनेन रुग्मदण्डेन सा त्वतपतिं परिवीजयन्त्या तं सन्निरीक्ष्य भगवान् सहसोत्थितः श्रीपर्यङ्कतः सकलधर्मभृतां वरिष्ठः आनम्यपादयुगलं शिरसा किरीटजुष्टेन साञ्जलिरविविशदासने स्वे तस्यावनिज्यचरणौ तदपस्वमूर्ध्ना बिभ्रज्जगद्गुरुतरोऽपि सतां पतिर्हि ब्रह्मण्यदेव इति यद्गुणनामयुक्तं तस्यैव यच्चरणशौचमशेषतीर्थम् सम्पूज्य देवऋषिमादिऋषिः पुराणो नारायणो नरस्खो विधिनोदितेन वाण्याभिभाष्यमितयामृतकल्पया च प्राह प्रभो भगवतः करवाम किन्ते। नारद उवाच नैवाद्भुतं त्वयि विभोऽखिललोकनाथे मैत्रीं जनेषु दधतश्च दमङ्खलानां निःश्रेयसाय जगतां स्थितिरक्षणाभ्यां स्वैरावतार उरुगाय विदामसुष्ठु दृष्टं तवाङ्घ्रियुगलं जनतापवर्गं ब्रह्मादिभिर्हृदि विचिन्त्यमगाधबोधैः संसारकूपपतितोत्तरणावलम्बन् ध्यायंश्चराम्यनुगृहाण यथा स्मृतिः स्यात् ततोऽन्यदा विशद्गेहं कृष्णपत्न्या स्म नारदः योगेश्वरेश्वरस्याङ्गयोगमाया विवित्सया दीव्यन्तमक्षभिस्तत्र प्रियया चोद्धवेन च पूजितः परया भक्त्या प्रत्युत्थानासनादिभिः पृष्टश्चाविदुषेवासौ कदा यातो भवानिति क्रियते किन्नु पूर्णानामपूर्णैरस्मदादिभिः
अथापि ब्रूहि नो ब्रह्मन् जन्मैतच्छोभनं कुरु। स तु विस्मित उत्थाय तूर्णमन्यदगाद्गृहम्। तत्राप्यचष्टगोविन्दं लालयन्तं शिशून् सुतान्। ततोऽन्यस्मिन् गृहे पश्यन् मज्जनाय कृतोद्यमम्। जुह्वन्तं च वितानाग्नीन् यजन्तं पञ्चभिर्मखैः। भोजयन्तं द्विजान् क्वापि भुञ्जानमवशेषितम्। क्वापि सन्ध्यामुपासीनं जपन्तं ब्रह्मवाग्यतम्। एकत्र चासि चर्मभ्याञ्चरन्तं शिष्यवर्त्मसु। अश्वैर्गजैरथैः क्वापि विचरन्तं गदाग्रजम्। क्वचिच्छयानं पर्यङ्के स्तूयमानं च वन्दिभिः। मन्त्रयन्तं च कस्मिंश्चिन्मन्त्रिभिश्चोद्धवादिभिः। जलक्रीडारतं क्वापि वारमुख्याबलावृतम्। कुत्रचिद्विजमुख्येभ्यो ददतङ्गास्वलङ्कृताः। इतिहासपुराणानि शृण्वन्तं मङ्गलानि च। हसन्तं हास्यकथया कदाचित् प्रियया गृहे। क्वापि धर्मं सेवमानमर्थकामौ च कुत्रचित्। ध्यायन्तमेकमात्मानं पुरुषं प्रकृतेः परम्। शुश्रूषन्तं गुरून् क्वापि कामैर्भोगैः सपर्यया। कुर्वन्तं विग्रहं कैश्चित् सन्धिं चान्यत्र केशवम्। कुत्रापि सह रामेण चिन्तयन्तं सतां शिवम्। पुत्राणां दुहितॄणां च काले विद्युपनायनम्। दारैर्वरैस्तत्सदृशैः कल्पयन्तं विभूतिभिः। प्रस्थापनोपनयनैरपत्यानां महोत्सवान्। वीक्ष्य योगेश्वरेशस्य येषां लोका विसिस्मिरे। यजन्तं सकलान् देवान् क्वचित् क्रतुभिरूर्जितैः। पूर्तयन्तं क्वचिद्धर्मं कूपारामालयादिभिः। चरन्तं मृगयां क्वापि हयमारुह्य सैन्धवम्। घ्नन्तं तीर्थे पशून्मेध्यान् परीतं यदुपुङ्गवैः। अव्यक्तलिङ्गप्रकृतिमन्तः पुरचरादिषु। क्वचिच्चरन्तं योगेशं तत्तद्भावबुभुत्सया। अथोवाच हृषीकेशं नारदः प्रहसन्निव। योगमायाबलं वीक्ष्य मानुषीमीयुषो रतिम्। नारद उवाच विदामयोगमायान्ते दुर्दर्शामपि योगिनाम्। योगेश्वरात्मन्निर्भातभवत्पादनिषेवया। अनुजानीहि मां देवलोकास्ते यशसा प्लुतान्। पर्यटामि तवोद्गायन् लीलां भुवनपावनीम्। श्रीभगवानुवाच ब्रह्मन् धर्मस्य वक्ताहं कर्तारमनुमोदकः। शिक्षयंस्तं लोकमिममास्थितः पुत्रमाखिदः। श्रीशुक उवाच इत्याचरन्तं सद्धर्मान् प्राक्सृष्टान् गृहमेधिनाम्। तमेव सर्वगेहेषु सत्त्वमेषां ददर्शः। कृष्णस्याचिन्त्यवीर्यस्य योगमायामहोदयम्। मुहुर्दृष्ट्वा ऋषिरभूद्विस्मितो जातकौतुकः। इत्यर्थधर्मकामेषु कृष्णेनावहितात्मना। सम्यक् सभाजितः प्रीतस्तमेवानुस्मरन् ययौ। एवं मनुष्यपदवीमनुवर्तमानो नारायणोऽखिलभवाय गृहीतशक्तिः। रेमे च 16 सहस्रवराङ्गनानां सव्रीडसौहृदनिरीक्षणः सजुष्टः। यानीह विश्वविलयोद्भववृत्तिहेतुः कर्माण्यनन्यविषयाणि हरिश्चकार। यस्त्वङ्गगायति शृणोत्यनुमोदते वा भक्तिर्भवेद् भगवति ह्यपवर्गमार्गे। श्रीशुक उवाच अथोषस्युपवृत्तायां कुक्कुटान् कूजतोषपन्। गृहीतकण्ठ्यः पतिभिर्माधव्यो विरहातुराः। वयांस्यरूरुवन् कृष्णं बोधयन्तीव वन्दिनः। गायत्स्वलिष्वदभ्रेषु मन्मन्दारवनवायुभिः। मुहूर्तं तन्तु वैदर्भीनामृष्यदपि शोभनम्।
परिरम्भणविश्लेषात् प्रियबाह्वन्तरङ्गता ब्राह्मे मुहूर्त उत्थाय वार्युपस्पृश्य माधवः दध्यौ प्रसन्नकरणस्वात्मानं तमसः परम् एकपरं ज्योतिरनन्यमद्वयं स्वसंस्थया नित्यनिरस्तकल्मषम् ब्रह्माख्यमस्योद्भवनादिहेतुभिः स्वलक्षणैर्लक्षितभावनिर्वृतिम् अथाप्लुतोऽम्भस्य मले यथाविधिक्रियाकलापं परिधाय वाससि चकारसन्ध्योपगमादिसत्तमो हुतानलो ब्रह्मजजापवाग्यतः उपस्थायार्कमुद्यन्तं तर्पयित्वात्मनः कलाः देवान् ऋषीन् पितॄन् वृद्धान् विप्रानभ्यर्च्य चात्मवान् धेनूनां रुग्मशृङ्गीणां साध्वीनां मौक्तिकस्रजां पयस्विनीनां गृष्टीनां सवत्सानां सुवाससां ददौ रौप्यखुराग्राणां क्षौमाजिनतिलैः सह अलङ्कृतेभ्यो विप्रेभ्यो बद्वं बद्वन् दिने दिने गोविप्रदेवता वृद्धान् गुरुभूतानि सर्वशः नमस्कृत्वात्मसम्भूतिं मङ्गलानि समस्पृशत् आत्मानं भूषयामास नरलोकविभूषणम् वासोभिर्भूषणैः स्वीयैर्दिव्यस्रगनुलेपनैः अवेक्ष्याज्यं तथादर्शं गोवृषद्विजदेवताः कामिनां सर्ववर्णानां पौरान्तःपुरचारिणाम् प्रादात् कामान् पृथक् कामैः प्रतोष्य प्रत्यनन्दत संविभज्याग्रतो विप्रान् स्रक्ताम्बूलानुलेपनैः सुहृदः प्रकृतेर्दारान् प्रायुङ्क्त च ततः स्वयम् तावत्सूत उपानीयस्यन्दनं परमाद्भुतम् सुग्रीवाद्यैर्हयैर्युक्तं प्रणम्यावस्थितोऽग्रतः गृहीत्वा पाणिना पाणिं सारथे रथमारुहत् सात्यक्युद्धवसंयुक्तः पूर्वाद्रिमिव भास्करः ईक्षितोऽन्तः पुरस्त्रीणां सव्रीडप्रेमवीक्षितैः कृच्छ्राद्विसृष्टो निरगाज्जातहासो हरन्मनः सुधर्माख्यां सभां सर्वैर्वृष्णिभिः परिवारितः प्राविशद्यन्निविष्टानान्न सन्त्यङ्गषडूर्मयः तत्रोपविष्टः परमासने विभुर्बभौ स्वभासा ककुभोऽवभासयन् वृतो नृसिंहैर्यदुभिर्यदुत्तमो यथोडुराजो दिवितारकागणैः तत्राथ मन्त्रिणो राजन्नानाहास्य रसैर्विभुम् उपतस्थुर्नटाचार्या नर्तक्यस्ताण्डवैः समम् मृदङ्गवीणामुरजवेणुतालदरस्वनैः ननृतुर्जगुस्तुष्टुवुश्च सूतमागधवन्दिनः तत्रस्था ब्राह्मणाः केचिदासीना ब्रह्मवादिनः पूर्वेषां पुण्ययशसां राज्ञां चाकथयन् कथाः तत्रैकः पुरुषो राजन्नागतो पूर्वदर्शनः विज्ञापितो भगवते प्रतीहारैः प्रवेशितः स नमस्कृत्य कृष्णाय परेशाय कृताञ्जलिः राज्ञामावेदयद्दुःखं जरासन्धोपरोधजम् ये तु दिग्विजये तस्य सन्नतिन्नाययुर्नृपाः प्रसह्यरुद्धास्तेनासन्नयुते द्वे गिरिव्रजे यां सन्देशः कृष्ण कृष्ण प्रमेयात्मन् प्रपन्नभयभञ्जन वयं त्वां शरणं यामो भवभीताः पृथग् धियः लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययन् त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यश्छिनत्यनिमिषाय नमोऽस्तु तस्मै कालो भवान् जगदिदं कलयावतीर्णः सद्रक्षणाय खलनिग्रहणाय चान्यत् कश्चित्त्वदीयमतियाति निदेशमीश किं वा जनः सुकृतमृच्छति तन्न विद्मः स्वप्नायितं नृपसुखं परतन्त्रमीश शश्वद्भयेन मृतकेन धुरं वहामः
हित्वा यदात्मनि सुखं तदनीह लभ्यं क्लिश्यामहेति कृपणास्तव माययेति तन्नो भवान् प्रणतशोकहराङ्घ्रियुग्मो रुद्धान् वियुङ्क्ष्वमगधाधिपकर्मपाशात् यो भूभुजो युतमतं गजवीर्यमेको बिभ्रद्रुरोध भवने मृगराडिवावीः यो वै त्वया द्विनवकृत्व उदात्तचक्रो भग्नो मृधे खलु भवन्तमनन्तवीर्यम् जित्वा नृलोकनिरतं सतुरूढदर्पो युष्मत्प्रजाः क्षिपति चाशु च तद्विधेहि इति मागधसंवृद्धा भवद्दर्शनकाङ्क्षिणः प्रपन्नाः पादमूलन्ते दीनानां शं विधीयताम्। श्रीशुक उवाच राजदूते ब्रुवत्येवं देवर्षिः परमद्युतिः बिभ्रत्पिङ्गजटाभारं प्रादुरासीद्यथा रविः गायन् गिरा मधुरया प्रियकर्माणि जन्म च द्रावयन्नघसङ्घांश्च लोकान् निरमयन् भृशम् तं दृष्ट्वा भगवान् कृष्णः सर्वलोकेश्वरेश्वरः ववन्द उत्थितः शीर्ष्णा ससभ्यः सानुगो मुदा सभाजयित्वा विधिवत्कृतासनपरिग्रहम् बभाषे सूनृतैर्वाक्यैः श्रद्धया तर्पयन् मुनिम् अपि स्विदद्य लोकानां त्रयाणामकुतो भयम् ननु भूयान् भगवतो लोकान् पर्यटतो गुणः न हि ते विदितं किञ्चित् लोकेष्वीश्वरकर्तृषु अथ पृच्छामहे युष्मान् पाण्डवानां चिकीर्षितम्। नारद उवाच दृष्टा मया ते बहुशो दुरत्यया माया विभो विश्वसृजश्च मायिनः भूतेषु भूमञ्चरतः स्वशक्तिभिर्वह्नेरिवच्छन्नरुचो रुचोद्भुताः तवेहितं कोर्हति साधु वेदितुं स्वमाययेदं सृजतो नियच्छतः यो विद्ययानात्मतया वसीयते तस्मै नमस्ते स्वविलक्षणात्मने जीवस्य यत्संसरतो विमोक्षणं न जायते नर्थवहाच्छरीरतः लीलावतारैः स्वयशः प्रदीपकं प्रज्वालयेस्त्वं तमहं प्रपद्ये अथाप्याश्रावये ब्रह्मन्नरदेव विडम्बितम् राज्ञः पैतृष्वसे यस्य भक्तस्य च चिकीर्षितम् यक्ष्यति त्वां मखेन्द्रेण राजसूयेन पाण्डवः नृपतिः पारमेष्ठ्येन तद्भवाननुमोदताम् तस्मिन् देवक्रतुवरे भवन्तं वैसुरादयः दिदृक्षवः समेष्यन्ति राजानश्च यशस्विनः श्रवणात् कीर्तनाध्यानात् पूयन्तेऽन्त्यावसायिनः तव ब्रह्ममयस्येष किमु ते क्षाभिमर्शिनः यस्यामलं दिवि यशः प्रथितं रसायां भूमौ च ते मलयशोऽथ दिशां वितानम् मन्दाकिनी च तव पादरजोहोर्मिः श्रीमत्पदास्पदगताथ पुनाति विश्वम्। श्रीशुक उवाच इत्युदीरितमाकर्ण्यदेवर्षेरुद्धवो ब्रवीत् सभ्यानां मतमाज्ञाय कृष्णस्य च महामतिः। धव उवाच यदुक्तं ऋषिणा देवसाचिव्यं यक्ष्यतस्त्वया कार्यं पैतृष्वसे यस्य रक्षा च शरणैषिणाम् यष्टव्यं राजसूयेन दिक्चक्रजयिना विभो अतो जरासुतवध उभयार्थो मतो हि मे अस्माकं च महानर्थो ह्येतेनैव भविष्यति यशश्च तव गोविन्दराज्ञो बन्धाद्विमुच्यतः सर्वैर्दुर्विषहो राजा नागायुतसमो बले बलिनामपि चान्येषां भीमसेन बलं विना द्वैरथे स तु जेतव्यो न शताक्षौहिणीयुतः ब्रह्मण्योऽभ्यर्थितो विप्रैर्न प्रत्याख्यातिकर्हिचित् ब्रह्मवेषधरो भूत्वा तं भिक्षेत वृकोदरः हनिष्यति न सन्देहो द्वैरथे तव सन्निधौ निमित्तमात्रमीशस्य विश्वसर्गनिरोधयोः
हिरण्यगर्भः शर्वश्च कालाख्यारूपिणस्तव गायन्ति ते विशदकर्मगृहेषु देव्यो राज्ञां स्वशत्रुवधमात्मविमोक्षणञ्च गोप्यश्च कुञ्जरपतेर्जनकात्मजायाः पित्रोश्च लब्धशरणा मुनयो वयञ्च जरासन्धवधः कृष्णभूर्यर्थायोपकल्प्यते प्रायः कालविपाकेन तव चाभिमतः क्रतुः। श्रीशुक उवाच इत्युद्धववचो राजन् सर्वतो भद्रमच्युतः देवर्षिर्यदुवृद्धाश्च रामश्च प्रत्यपूजयन् अथादिशत्प्रयाणाय भगवान् देवकीसुतः भृत्यान् दारुकजैत्रादीननुज्ञाप्य गुरून् विभुः स निर्गम्यावरोधान् स्वान् ससुतान् सपरिच्छदान् सङ्कर्षणमनुज्ञाप्य यदुराजञ्च शत्रुः सूतोपनीतं स्वरथमारुहद्गरुडध्वजम् ततो रथद्विपभटसादिनायकैः करालया परिवृत आत्मसेनया मृदङ्गभैर्यानकशङ्खगोमुखैः सङ्घुष्टया वै ककुभो निराक्रमत् प्रियाश्च काश्चन शिबिकाभिरच्युतं सहात्मजाः पतिमनुसुव्रता ययुः वराम्बराभरणविलेपनस्रजस्सु संवृता नृभिरसि चर्मपाणिभिः नरोष्ट्रगोमहिषखराश्वतर्यनः करेणुभिः परिजनवारयोषितः त्वलङ्कृताः पटकुटिकम्बलाम्बराद्युपस्करा ययुरधियुज्य सर्वशः बलं बृहध्वजपटच्छत्रचामरैर्वरायुधाभरणकिरीटवर्मभिः दिवांशुभिस्तु मुलरवं बभौरवेर्यथार्णवः शुभिततिमिङ्गिलोर्मिभिः अथो मुनिर्यदुपतिना सभाजितः प्रणम्यतं हृदि निदधद्विहाय सा निशम्यागाद्व्यवसितमाहृतार्हणो मुकुन्दसन्दर्शननिर्वृतेन्द्रियः राज्ञान् दूतमुवाचेदं भगवान् प्रेमया गिरा मा भैष्टदूतभद्रं वो घातयिष्यामि मागधम् इत्युक्तः प्रस्थितो दूतो यथावदवदन् नृपान् तेऽपि सन्दर्शनं शौरेः प्रत्यैक्षन्त मुमुक्षवः आनर्तसौ वीरमरूंस्तीर्त्वा विनशनं हरिः नदीर्गिरीनतीयाय पुरग्रामव्रजाकरान् ततो दृषद्वतीं तीर्त्वा मुकुन्दोत्थ सरस्वतीं पाञ्चालानथमत्स्यांश्च शक्रप्रस्थमथागमत् तमुपागतमाकर्ण्य प्रीतो दुर्दर्शनं नृणाम् अजातशत्रुर्निरगात्सोपाध्यायः सुहृद्रुतः गीतवादित्रघोषेण ब्रह्मघोषेण भूयसा अभ्ययात्स हृषीकेशं प्राणाः प्राणमिवागतम् दृष्ट्वा विक्लिन्नहृदयः कृष्णस्नेहेन पाण्डवः चिराद्दृष्टं प्रियतमं सस्वजे स्म पुनः पुनः दोर्भ्यां परिष्वज्य रमालयालयं मुकुन्दगात्रं नृपतिर्हताशुभः लेभे परान्निर्वृतिमश्रुलोचनो हृष्यत्तनुर्विस्मृतलोकविभ्रमः तं मातुलेयं परिरभ्य निर्वृतो भीमस्मयन् प्रेमजलाकुलेन्द्रियः यमौ किरीटी च सुहृत्तमं मुदा प्रवृद्धबाष्पाः परिरेभिरेच्युतम् अर्जुनेन परिष्वक्तो यमाभ्यामभिवन्दितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः मानिनो मानयामास कुरुसृञ्जयकेकयान् सूतमागधगन्धर्वा बन्दिनश्चोपमन्त्रिणः मृदङ्गशङ्खपटः वीणापणववेणुभिः ब्राह्मणाश्चारविन्दाक्षं तुष्टुवुर्ननृतुर्जगुः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकशिखामणिः संस्तूयमानो भगवान् विवेशालङ्कृतं पुरम् संसिक्तवर्त्मकरिणां मदगन्धतोयैश्चित्रध्वजैः कनकतोरणपूर्णकुम्भैः मृष्टात्मभिर्वरदुकूलविभूषणस्रग्गन्धैर्नृभिर्युवतिभिश्च विराजमानम्
उद्दीप्तदीपावलिभिः प्रतिसद्मजालनिर्यातधूपरुचिरं विलसत्पताकम् मूर्धन्यहेमकलशैरजतोरुषङ्गैर्जुष्टं ददर्श भवनैः कुरु राजधाम प्राप्तन्निशम्य नरलोचनपानपात्रमौत्सुक्यविश्लथितकेशदुकूलबन्धाः सद्यो विसृज्य गृहकर्मपतीन् स्वतल्पे द्रष्टुं ययुर्युवतयः स्मनरेन्द्रमार्गे तस्मिन् ससङ्कुल इभाश्वरथद्विपद्भिः कृष्णं सभार्यमुपलभ्य गृहाधिरूढाः नार्यो विकीर्य कुसुमैर्मनसोपगुह्य सुस्वागतं विदधुरुच्छ्रितवीक्षितेन ऊचुस्त्रियः पथि निरीक्ष्य मुकुन्दपत्नीस्तारा यथोडुपसहाः किमकार्यमूभिः यच्चक्षुषां पुरुषमौलिरुदारः सलीलावलोककलयोत्सवमातनोति तत्र तत्रोपसङ्गम्य पौरा मङ्गलपाणयः चक्रुः सपर्यां कृष्णाय श्रेणीमुख्या हतैनसः अन्तःपुरजनैः प्रीत्या मुकुन्दः फुल्ललोचनैः ससम्भ्रमैरभ्युपेतः प्राविशद्राजमन्दिरम् पृथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरम् प्रीतात्मोत्थाय पर्यङ्कात् सस्नुषा परिषस्वजे गोविन्दं गृहमानीय देवदेवेशमादृतः पूजायान्नाविदत्कृत्यं प्रमोदोपहतो नृपः पितृष्वसुर्गुरुस्त्रीणां कृष्णश्चक्रेऽभिवादनम् स्वयं च कृष्णया राजन् भगिन्या चाभिवादितः श्वश्रा सञ्चोदिता कृष्णा कृष्णपत्नीः सुवर्चसः आनर्च रुक्मिणीं सत्यां भद्रां जाम्बवतीं तथा कालिन्दीं मित्रविन्दां च शैभ्यान्नाग्नजितीं सतीम् अन्याश्चाभ्यागतायास्तावासस्रं मण्डनादिभिः सुखन्निवासयामास धर्मराजो जनार्दनम् ससैन्यं सानुगामात्यं सभार्यं च नवन्नवम् तर्पयित्वा खाण्डवेन वह्निं पाण्डवसंयुतः मोचयित्वा मयं येन राज्ञो दिव्या सभाहृता उवास कतिचिन्मासान् राज्ञः प्रियचिकीर्षया विहरन् रथमारुह्य फल्गुनेन भटैर्वृतः श्रीशुक उवाच एकदा तु सभामध्य आस्थितो मुनिभिर्वृतः ब्राह्मणैः क्षत्रियैर्वैश्यैर्भ्रातृभिश्च युधिष्ठिरः आचार्यैः कुलवृद्धैश्च ज्ञातिसम्बन्धिबान्धवैः सर्वेषामेव चैतेषामाभाष्येदमुवाचः युधिष्ठिर उवाच क्रतुराजेन गोविन्दराजसूयेन पावनीः यक्ष्ये विभूतिर्भवतस्तत्सम्पादयनः प्रभो त्वत्पादुके अविरतं परिये चरन्ति ध्यायन्त्यभद्रनशने सुधियो गृणन्ति विन्दन्ति ते कमलनाभभवापवर्गमाशासते यदित आशिष ईशनान्ये तद्देवदेव भवतश्चरणारविन्दसेवानुभावमिह पश्यतु लोक एषः ये त्वां भजन्ति न भजन्त्युत वो भयेषान्निष्ठां प्रदर्शय विभो कुरु सृञ्जयानाम् न ब्रह्मणः स्वपरभेदमतिस्तव स्यात् सर्वात्मनः समदृशः स्वसुखानुभूतेः संसेवया सुरतरोरिव ते प्रसादः सेवानुरूप उदयो न विपर्ययोऽत्र श्रीभगवानुवाच सम्यग्व्यवसितं राजन् भवता शत्रुकर्शन कल्याणी येन ते कीर्तिर्लोकाननुभविष्यति ऋषीणां पितृदेवानां सुहृदामपि नः प्रभो सर्वेषामपि भूतानामीप्सितः क्रतुराडयम् विजित्य नृपतीन् सर्वान् कृत्वा च जगतीं वशे संभृत्य सर्वसंभारानाहरस्व महाक्रतुम् एते तु भ्रातरो राजन् लोकपालांशसम्भवाः वशेऽस्मि तव ताताहं दुर्जयो यो कृतात्मभिः न कश्चिन्मत्परं लोके तेजसा यशसा श्रिया
विभूतिभिर्नाभिभवेद्देवोऽपि किमु पार्थिवाः। श्रीशुक उवाच निशम्य भगवद्गीतं प्रीत्युत्फुल्लमुखाम्बुजः भ्रातॄन् दिग्विजये युङ्क्तविष्णुतेजोपबंरहितान् सह देवं दक्षिणस्यामादिशत्सहस्रञ्जयैः दिशि प्रतीच्यान्नकुलमुदीच्यां सव्यसाचिनम् प्राच्यां वृकोदरं मत्स्यैः कैकयैः सह मद्रकैः ते विजित्य नृपान् वीरानाजह्रुर्दिव्यमञ्जसा अजातशत्रवे भूरिद्रविणं नृपयक्ष्यते श्रुत्वा जितं जरासन्धं नृपतेर्ध्यायतो हरिः आहोपायन्तमेवाद्य उद्धवो यमुवाचः भीमसेनोऽर्जुनः कृष्णो ब्रह्मलिङ्गधरास्ततः जग्मुर्गिरिव्रजन्तात बृहद्रथसुतो यतः तं गत्वातिथ्यवेलायां गृहेषु गृहमेधिनाम् ब्रह्मण्यं समयाचन्तराजन्या ब्रह्मलिङ्गिनः राजन् विद्यतिथीनस्मानर्थिनो गृहमागतान् तन्नः प्रयच्छ भद्रन्ते यद्वयं कामयामहे किं दुर्मर्शन्ति तिक्षूणां किमकार्यमसाधुभिः किन्न देयं वदान्यानां कः परः समदर्शिनाम् यो नित्येन शरीरेण सताङ्गेयं यशोध्रुवम् नाचिनोति स्वयं कल्पः स वाच्यः शोच्य एव सः हरिश्चन्द्रो रन्तिदेव उञ्छवृत्तिः शिबिर्बलिः व्याधः कपोतो बहवो ह्यध्रुवेण ध्रुवं गताः। श्रीशुक उवाच स्वरैराकृतिभिस्तांस्तु प्रकोष्ठैर्ज्याहतैरपि राजन्यबन्धून् विज्ञाय दृष्टपूर्वानचिन्तयत् राजन्यबन्धवो ह्येते ब्रह्मलिङ्गानि बिभ्रति ददामि भिक्षितं तेभ्य आत्मानमपि दुस्त्यजम् बलेर्न श्रूयते कीर्तिर्वितता दिक्ष्वकल्मषा ऐश्वर्याद्भ्रंशितस्यापि विप्रव्याजेन विष्णुना श्रियञ्जिहीर्षतेन्द्रस्य विष्णवे द्विजरूपिणे जानन्नपि महीं प्रादाद्वार्यमाणोऽपि दैत्यराट् जीवता ब्राह्मणार्थाय कोऽन्वर्थः क्षत्रबन्धुना देहेन पतमानेन नेहता विपुलं यशः इत्युदारमतिः प्राह कृष्णार्जुनवृकोदरान् हे विप्राव्रियतां कामो ददान्यात्मशिरोऽपि वः। श्रीकृष्ण उवाच युद्धन्नो देहि राजेन्द्रद्वन्द्वशो यदि मन्यसे युद्धार्थिनो वयं प्राप्ता राजन्यानान्नकाङ्क्षिणः असौ वृकोदरः पार्थस्तस्य भ्रातार्जुनो ह्ययम् अनयोर्मातुलेयं मां कृष्णं जानीहि ते रिपुम् एवमावेदितो राजा जहासोच्चैः समागधः आह चामर्षितो मन्दो युद्धं तर्हि ददामि वः न त्वया भीरुणा योत्स्ये युधि विक्लवचेतसा मधुरां स्वां पुरीं त्यक्त्वा समुद्रं शरणं गतः अयं तु वयसा तुल्यो नातिसत्त्वो न मे समः अर्जुनो नो भवेद्योद्धा भीमस्तुल्यबलो मम इत्युक्त्वा भीमसेनाय दत्त्वा समहतीं गदां द्वितीयां स्वयमादाय निर्जगामपुराद् बहिः ततः समरबले वीरौ संसक्ता वितरेतरम् जघ्नतुर्वज्रकल्पाभ्यां गदाभ्यां रणदुर्मदौ मण्डलानि विचित्राणि सव्यं दक्षिणमेव च चरतो शुशुभे युद्धं नटयोरिवरङ्गिणोः ततश्चटचटा शब्दो वज्रनिष्पेषसन्निभः गदयोः क्षिप्तयो राजन्दन्तयोरिवदन्तिनोः ते वै गदे भुजजवेन निपात्यमाने अन्योन्ययोः सकटिपादकरोरुजत्रून् चूर्णीबभूवतुरुपेत्य यथार्कशाखे संयुध्यतोर्द्विरदयोरिव दीप्तसन्ध्योः
शत्रोर्जन्ममृती विद्वान् जीवितं च जराकृतम् पार्थमाप्याययन् स्वेन तेजसा चिन्तयद्धरिः सञ्चित्यारिवधोपायं भीमस्यामोघदर्शनः दर्शयामास विटपं पाटयन्निव संज्ञया एकं पादं पदाक्रम्य दोर्भ्यामन्यं प्रगृह्य सः गुदतः पाटयामास शाखामिव मतङ्गजः एकपादोरुवृषणकटिपृष्ठस्तनांसके एकबाह्वक्षिभ्रूकर्णे शकले ददृशुः प्रजाः हाहाकारो महानासीन्निहते मागधेश्वरे पूजयामास तुर्भीमं परिरभ्य जयाच्युतौ सह देवं तत्तनयं भगवान् भूतभावनः अभ्यषिञ्चदमेयात्मा मागधानां पतिं प्रभुः मोचयामास राजन्यान् समृद्धा मागधेन ये। श्रीशुक उवाच अयुते द्वेषतान्यष्टौ लीलया युधिनिर्जिताः विनिर्गता गिरिद्रोण्यां मलिनो मलवाससः क्षुक्षामाः शुष्कवदनाः संरोधपरिकर्षिताः ददृशुस्ते घनश्यामं पीतकौशेयवाससम् श्रीवत्साङ्कं चतुर्बाहुं पद्मपत्रनिभेक्षणम् चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलम् पद्महस्तं गदाशङ्खरथाङ्गैरुपलक्षितम् किरीटहारकटकटिसूत्राङ्गदान्वितम् भ्राजद्वरमणिग्रीवन्निवीतं वनमालया पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यामीहन्त इव चेतसा प्रणेमुर्हतपाप्मानो मूर्धभिः पादयोर्हरेः कृष्णसन्दर्शनाह्लादध्वस्तसंरोधनक्लमाः प्रशशंसुरहृषीकेशङ्गीर्भिः प्राञ्जलयो नृपाः राजानवूचुः नमस्ते देवदेवेश प्रपन्नार्तिहराव्यय प्रपन्नान् पाहि नः कृष्णनिर्विण्णान् घोरसंसृतेः नैव नाथाभ्यसूयामो मागधं मधुसूदन अनुग्रहो यद्भवतो राज्ञां राज्यच्युतिर्विभो राज्यैश्वर्यमदोन्नद्धा न श्रेयो विन्दते नृपाः त्वन्मायामोहिता नित्या मन्यन्ते सम्पदश्चलाः मृगतृष्णां यथा बाला मन्यन्ते उदकाशयम् एवं वैकारिकीं मायामयुक्ता वस्तु चक्षते वयं पुरा श्रीमदनष्टबुद्धयो जिहीर्षया स्या इतरेतरस्पृधः घ्नन्तः प्रजास्वा अपि निर्घृणाः प्रभो मृत्युं परन्त्वामगणय्य दुर्मदाः त एव कृष्णाद्यगभीररंहसा अनन्तवीर्येण विचालिताः श्रियः कालेन तद्वै भवतोऽनुकम्पया विनष्टदर्पाश्चरणौ स्मरामहे अथो न राज्यं मृगतृष्णरूपितं देहेन शश्वत्पतता रजो भुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनम् तन्नः समादिशोपायं येन ते चरणाब्जयोः स्मृतिर्यथा न विरमेदपि संसरतामिह कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुक उवाच संस्तूयमानो भगवान् राजभिर्मुक्तबन्धनैः तानाह करुणस्तात शरण्यश्लक्ष्णया गिरा। श्रीभगवानुवाच अद्य प्रभृतिवो भूपा मय्यात्मन्यखिलेश्वरे सुदृढा जायते भक्तिर्बाढमाशासितं तथा दिष्ट्या व्यवसितं भूपा भवन्तरुतभाषिणः श्रियैश्वर्यमदोन्नाहं पश्यतोन्मादनं नृणाम् हैहयो नहुषो वेनो रावणो नरकोपरे श्रीमदाध्वंसितास्थानाद्देवदैत्यनरेश्वराः सञ्चिन्तयत विज्ञाय देहाद्युत्पाद्यमन्तवत्
मां यजन्तोध्वरैर्यत्ताः प्रजा धर्मेण रक्षत सन्तन्वन्तः प्रजातन्तून् सुखदुःखे भवाभवौ प्राप्ताप्राप्तं च सेवन्तो मच्चित्ता विचरिष्यथ उदासीनाश्च देहादावात्मा रामाद्धृतव्रताः मय्यावेश्य मनः सम्यं मामन्ते ब्रह्म यास्यथ। श्रीशुक उवाच इत्यादिश्य नृपान् कृष्णो भगवान् भुवनेश्वरः तेषान्ययुक्तपुरुषान् स्त्रियो मज्जनकर्मणि सपर्यांकारयामास सह देवेन भारत नरदेवोचितैर्वस्त्रैर्भूषणैः स्रग्विलेपनैः भोजयित्वा वरान्नेन सुस्नातान् समलङ्कृतान् भोगैश्च विविधैर्युक्तास्ताम्बूलाद्यैर्नृपोचितैः ते पूजिता मुकुन्देन राजानो मृष्टकुण्डलाः विरेजुर्मोचिताः क्लेशात् प्रावृडन्ते यथा ग्रहाः रथान् सदश्वानारोप्य मणिकाञ्चनभूषितान् प्रीणय्य सूनृतैर्वाक्यैः स्वदेशान् प्रत्ययापयत् त एवं मोचिताः कृच्छ्रात् कृष्णेन सुमहात्मना ययुस्तमेव ध्यायन्तः कृतानि च जगत्पतेः जगदुः प्रकृतिभ्यस्ते महापुरुषचेष्टितम् यथान्वशासद्भगवान् तथा चक्रुरतन्द्रिताः जरासन्धं घातयित्वा भीमसेनेन केशवः पार्थाभ्यां संयुतः प्रायात् सह देवेन पूजितः ते गत्वा खाण्डवप्रस्थं शङ्खान् दध्मुर्जितारयः हर्षयन्तः स्वसुहृदो दुर्हृदाञ्चासुखावहाः तच्छ्रुत्वा प्रीतमनस इन्द्रप्रस्थनिवासिनः मेनिरेमागधं शान्तं राजा प्राप्तमनोरथः अभिवाद्याथ राजानं भीमार्जुनजनार्दनाः सर्वमाश्रावयाञ्चक्रुरात्मना यदनुष्ठितम् निशम्य धर्मराजस्तु केशवेनानुकम्पितम् आनन्दाश्रुकणान्मुञ्चन् प्रेम्णा नोवाच किञ्चन। श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्धवधं प्रभो कृष्णस्य चानुभावन्तं श्रुत्वा प्रीतस्तमब्रवीत्। युधिष्ठिर उवाच यस्य त्रिलोकगुरवः सर्वलोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनम् स भवानरविन्दाक्षदीनानामीशमानिनाम् धत्तेऽनुशासनं भूमंस्तदत्यन्तविडम्बनम् न ह्येकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजो ह्रसते च यथा रवेः न च ते जितभक्तानां ममाहमिति माधव त्वन्तवेति च नानाधीः पशूनामिव वैकृता। इत्युक्त्वा याज्ञिये काले वंव्रे युक्तान् सरुत्विजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठश्च वनः कण्वो मैत्रेयः कवशस्त्रितः विश्वामित्रो वामदेवः सुमतिर्जैमिनिः क्रतुः पैलः पराशरो गर्गो वैशम्पायन एव च अथर्वा काश्यपो धौम्यो रामो भार्गव आसुरिः वीतिहोत्रो मधुच्छन्दा वीरसेनो कृतव्रणः उपाहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सह सुतो विदुरश्च महामतिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा यज्ञदिदृक्षवः तत्रेयुः सर्वराजानो राज्ञां प्रकृतयो नृप ततस्तद्देवयजनं ब्राह्मणाः स्वर्णलाङ्गलैः कृष्ट्वा तत्र यथा न्यायं दीक्षयाञ्चक्रिरे नृपम् हैमः किलोपकरणो वरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः
सगणाः सिद्धगन्धर्वा विद्याधरमहोरगाः मुनयो यक्षरक्षांसि खगाः किन्नरचारणाः राजानश्च समाहूता राजपत्न्यश्च सर्वशः राजसूयं समीयुस्मराज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सूपपन्नमविस्मिताः अयाजयन्महाराजयाजका देववर्चसः राजसूयेन विधिवत्प्रचेतसमिवामराः सौत्ये हन्यवनीपालो याजकान् सदसस्पतीन् अपूजयन्महाभागान् यथावत् सुसमाहितः सदस्याग्रार्हणार्हं वै विमृशन्तः सभासदः नाध्यगच्छन्ननैकान्त्यात् सह देवस्तदाब्रवीत् अर्हति ह्यच्युतः श्रैष्ठ्यं भगवान् सात्वतां पतिः एष वै देवताः सर्वा देशकालधनादयः यदात्मकमिदं विश्वं क्रतवश्च यदात्मकाः अग्निराहुतयो मन्त्राः साङ्ख्यं योगश्च यत्परः एक एवाद्वितीयो सा वै तदात्म्यमिदं जगत् आत्मनात्माश्रयः सभ्याः सृजत्यवतिहन्त्यजः विविधानीह कर्माणि जनयन् ह्यनपेक्षया ईहते यदयं सर्वं श्रेयो धर्मादिलक्षणम् तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवञ्चेत् सर्वभूतानामात्मनश्चार्हणं भवेत् सर्वभूतात्मभूताय कृष्णायानन्यदर्शिने देयं शान्ताय पूर्णाय दत्तस्यानन्त्यमिच्छता श्रीशुक उवाच इत्युक्त्वा सह देवो भूत्तूष्णीं कृष्णानुभाववित् तच्छ्रुत्वा तुष्टुवुः सर्वे साधु साध्विति सत्तमाः श्रुत्वानुजेरितं राजा ज्ञात्वा हार्दं सभासदां समर्हयद्धृषीकेशं प्रीतः प्रणयविह्वलः तत्पादाववनिज्यापः शिरसा लोकपावनीः सभार्यः सानुजामात्यः सकुटुम्बो वहन्मुदा वासोभिः पीतकौशेयैर्भूषणैश्च महाधनैः अर्हयित्वाश्रुपूर्णाक्षो नाशकत् समवेक्षितुम् इत्थं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तङ्खात्पेतुः पुष्पवृष्टयः इत्थन्निशम्यदमघोषसुतः स्वपीठादुत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदस्यमर्षात् संश्रावयन् भगवते परुषाण्यभीतः ईशो दुरत्ययः काल इति सत्यवती श्रुतिः वृद्धानामपि यद्बुद्धिर्बालवाक्यैर्विभिद्यते यूयं पात्रविदां श्रेष्ठा मामन्ध्वं बालभाषितम् सदसस्पतयः सर्वे कृष्णो यत्सम्मतोऽर्हणे तपोविद्याव्रतधरान् ज्ञानविध्वस्तकल्मषान् परमर्षीन् ब्रह्मनिष्ठान् लोकपालांश्च पूजितान् सदसस्पतीनतिव्रज्य गोपोऽयं कुलपांसनः यथा काकः पुरोडाशं सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्वधर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं शप्तं सद्भिर्विगर्हितं वृथापानरतं मत्तं सपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हि त्वैते ब्रह्मवर्चसः समुद्रं दुर्गमाश्रित्य बाधन्ते दस्यवः प्रजाः एवमादीन्यभद्राणि बभाषे नष्टमङ्गलः नोवाच किञ्चिद्भगवान् यथा सिंहः शिवारुतम् भगवन्निन्दनं श्रुत्वा दुःसहन् तत्सभासदः कर्णौ पिधाय निर्जग्मुः शपन्तश्चेदिपं मृषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य च ततो नापैति यः सोऽपि यात्यधः सुकृताच्युतः ततः पाण्डुसुताः क्रुद्धा मत्स्यकैकेयसृञ्जयाः
उदायुधाः समुत्तस्थुः शिशुपालजिघांसवः ततश्चैद्यस्त्वसम्भ्रान्तो जगृहे खड्गचर्मणि भर्त्सयन् कृष्णपक्षीयान् राज्ञः सदसि भारत तावदुत्थाय भगवांस्तान् निवार्य स्वयं मृषा शिरः क्षुरान्तचक्रेण जहारापततो रिपोः शब्दः कोलाहलोत्थासीच्छिशुपाले हते महान् तत्राततायिनो भूपा दुद्रुवुर्जीवितैषिणः चैद्यदेहोत्थितं ज्योतिर्वासुदेवमुपाविशत् पश्यतां सर्वभूतानामुल्केव भुवि खाच्युता जन्मत्रयानुगुणितवैरसंरब्धया धिया ध्यायंस्तन्मयतां यातो भावो हि भवकारणम् वर्णितं तदुपाख्यानं मया ते बहुविस्तरम् वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः ऋत्विग्भ्यः ससदस्येभ्यो दक्षिणां विपुलामदात् सर्वान् सम्पूज्य विधिवच्चक्रे वभृथमेकराट् साधयित्वा क्रतुं राज्ञः कृष्णो योगेश्वरेश्वरः हत्वा च चेदिपं तत्र विजहार यथा सुखम् राजसूयावभृत्येन स्नातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुशुभे सुरराडिव राज्ञा सभाजिताः सर्वे सुरमानवखेचराः कृष्णं क्रतुं च शंसन्तः स्वधामानि मुदाययुः य इदं कीर्तयेद्विष्णुं कर्म चैद्यवधादिकम् राज्ञां मोक्षविधानं च सर्वपापैः प्रमुच्यते राजोवाच अजातशत्रोस्तं दृष्ट्वा राजसूयमहोदयम् सर्वे मुमुदिरे ब्रह्मन् देवा ये च समागताः दुर्योधनं वर्जयित्वा राजानऋषयः सुराः इति श्रुतन्नो भगवंस्तत्र कारणमुच्यताम् श्रीशुक उवाच पितामहस्य ते यज्ञे राजसूये महात्मनः बान्धवाः परिचर्यायां तस्यासन् प्रेमबन्धनाः भीमो महानसाध्यक्षो धनाध्यक्षः सुयोधनः सहदेवस्तु पूजायान्नकुलो द्रव्यसाधने सतां शुश्रूषणे जिष्णुः कृष्णुः पादावने जने परिवेषणे द्रुपदजाकर्णो दाने महामनाः युयुधानो विकर्णश्च हार्दिक्यो विदुरादयः बाह्लीकपुत्रा भूर्याद्या ये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्रराज्ञः प्रियचिकीर्षया ऋत्विक्सदस्य बहुवित्सु सुहृत्तमेषु स्विष्टेषु सूनृतमहार्हणदक्षिणाभिः चैद्ये च सात्वतपतेश्चरणं प्रविष्टे चक्रुस्ततस्त्ववभृतस्नपनन्द्युनद्याम् मृदङ्गशङ्खपणवधुन्धुर्यानकगोमुखाः वादित्राणि विचित्राणि नेदुरारान्महोत्सवे नर्तक्यो नन्द्रतुर्हृष्टा गायका यूथशो जगुः वीणावेणुतलोन्नादस्तेषां सदिवमस्पृशत् चित्रध्वजपताकाढ्यैरिभेन्द्रस्यन्दनादिभिः स्वलङ्कृतैर्भटैर्भूपा निर्ययूरुग्ममालिनः यदुसृञ्जयकाम्बोजाः कुरुकोसलकेकयाः कम्पयन्तो भुवं सैन्यैर्यजमानपुरःसराः सदस्यर्त्विग्द्विजश्रेष्ठा ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वास्तुष्टुवुः पुष्पवर्षिणः स्वलङ्कृता नरा नार्यो गन्धस्रग्भूषणाम्बरैः विलिम्पन्तोऽभिषिञ्चन्तो विजह्रुर्विविधैरसैः तैलकोरसगन्धोदहरिद्रासान्द्रकुङ्कुमैः पुंभिर्लिप्ताः प्रलिम्पन्त्यो विजह्रुर्वारयोषितः गुप्ता नृभिर्निरगमन्नुपलब्धुमेतद्देव्यो यथा दिवि विमानवरैर्नृदेव्यः
तामातुलेयसखिभिः परिषिच्यमानाः सव्रीडः स विकसद्वदना विरेजुः तादेवरानुतसखीन् शिशिचुर्धृतीभिः क्लिन्नाम्बराविरुतगात्रकुचोरुमध्याः अत्सुक्यमुक्तकबरच्यवमानमाल्याः क्षोभन्दधुरमलधियां रुचिरैः समेताः ससम्राड्रथमारूढः सदश्वं रुग्ममालिनम् व्यरोचतः स्वपत्नीभिः क्रियाभिः क्रतुराडिव पत्नी संव्याजावभृत्यैश्चरित्वा ते तमृत्विजः आचान्तं स्नापयाञ्चक्रुर्गङ्गायां सह कृष्णया दिवि दुन्दुभयो नेदुर्नरदुन्दुभिभिः समम् मुमुचुः पुष्पवर्षाणि देवर्षिपितृमानवाः सस्नुस्तत्र ततः सर्वे वर्णाश्रमयुता जनाः अथ राजा हते क्षौमे परिधाय स्वलङ्कृतः ऋत्विक्सदस्य विप्रादीनानर्च्याभरणाम्बरैः बन्धून् ज्ञातीन् नृपान् मित्रसुहृदोऽन्याश्च सर्वशः अभीक्ष्णं पूजयामास नारायणपरो नृपः सर्वे जनाः सुररुचो मणिकुण्डलस्रगुष्णीशकञ्चुकदुकूलमहार्घ्यहाराः नार्यश्च कुण्डलयुगालकवृन्दजुष्टवक्त्रश्रियः कनकमेखलया विरेजुः अथर्त्विजो महाशिक्षाः सदस्या ब्रह्मवादिनः विप्रक्षत्रियविक्षूद्रा राजानो ये समागताः देवर्षिपितृभूतानि लोकपालाः सहानुगाः पूजितास्तमनुज्ञाप्य स्वधामानि ययुर्मुदा हरिदासस्य राजर्षे राजसूयमहोदयम् नैवातृप्यन् प्रशंसन्तः पिबन्मर्त्यो यथामृतम् ततो युधिष्ठिरो राजा सुहृत्सम्बन्धिबान्धवान् प्रेम्णा निवारयामास कृष्णं च त्यागकातरः भगवानपि तत्राङ्गन्यवात्सीत् तत्प्रियङ्करः प्रस्थाप्य यदुवीरान् स्वान् साम्बादींस्तु कुशस्थलीम् इत्थं राजा धर्मसुतो मनोरथमहार्णवम् सुसमृद्धं समुत्तीर्य कृष्णेनासीद्गतज्वरः एकदान्तःपुरे तस्य वीक्ष्य दुर्योधनश्रियम् अतप्यद्राजसूयस्य महित्वं चाच्युतात्मनः यस्मिन्नरेन्द्रदितिजेन्द्रसुरेन्द्रलक्ष्म्यो नानाविभान्ति किल विश्वसृजोपकृप्ताः ताभिः पतीन्द्रुपदराजसुतोपतस्थे यस्यां विषक्तहृदयः कुरु राजयेषः यस्मिंस्तदा मधुरिपोर्महिषी सहस्रं शोणीभरेण शनकैः क्वणदङ्घ्रिशोभम् वक्षः सुचारुकुचकुङ्कुमशोणहारं श्रीमन्मुखं च चलकुण्डलकुन्तलाढ्यम् सभायां मयकृप्तायां क्वापि धर्मसुतो विराट् वृतोऽनुजैर्बन्धुभिश्च कृष्णेनापि स्वचक्षुषा आसीनः काञ्चने साक्षादासने मघवानिव पारमेष्ठ्यश्रिया जुष्टस्तूयमानश्च बन्दिभिः उपास्यमानो विप्रेन्द्रैर्नानादेशसमागतैः दोधूयमानो धवलैर्बालव्यजनसङ्कुलैः रराजराजशार्दूलो दिवि देवपतिर्यथा तत्र दुर्योधनो मानीपरीतो भ्रातृभिः प्रियैः किरीटमालीन्यविशदसि हस्तः क्षिपन्नृषा स्थलेऽप्यगृह्णाद्वस्त्रान्तं हरिनीलोपलाचिते स्थलं पुष्करिणीं मत्वा सर्वे तञ्जहसुर्जनाः आगच्छन्नेव मुर्वीशः पुरः पुष्करिणीं क्वचित् विलोक्य स्फाटिकां भूमिं मन्वानोऽन्यपतज्जले जहास भीमस्तं दृष्ट्वा स्त्रियो भूपाश्च केचन निवार्यमाणा अप्यङ्गराज्ञा कृष्णानुमोदिताः अजातशत्रुराकर्ण्यवस्त्रस्रग्भूषणादिकम् सम्प्रेष्याह्वापयामास साम्नायायेगेश्वरेण च तदनादृत्य सत्कारं व्रीडावनतकन्धरः
जाज्वल्यमानहृदयो न जगाम तदन्तिकम् सव्रीडितो वाग्वदनो रुषाज्वलन्निष्क्रम्य तूष्णीं प्रययौ गजाह्वयम् हाहेति शब्दः सुमहानभूत् सतामजातशत्रुर्विमना इवाभवत् बभूव तूष्णीं भगवान् भुवो भरञ्जिहीर्षुरात्मे हितमात्मनि स्मरन् तदा विरासीज्जगदीशसन्निधौ मुनिः सुराराधितपादपङ्कजः उपेत्य नारदः सर्वैः सदस्यैः परिपूजितः कृष्णेनाभ्यर्चितः सम्यगुपविष्टो नृपान्तिके उवाच धर्मराजस्तं प्रणिपत्य यथाविधि भवान् सर्वत्र गोब्रह्मन् सर्वकालेष्वसङ्गतः नृपाणां शौर्ययुक्तानां सर्वमण्डलवासिनाम् इदानीं कथमः शूरो नित्योद्योगेन वर्तते इति तेनोदितां वाणीमाकर्ण्यमुनिरब्रवत् नारद उवाच भग्नदर्पा नृपाः सर्वे कृष्णेनाप्रतिमौजसा वसन्ति विषये स्वे स्वे नष्टचेष्टा गतश्रियः एक एव महोत्साहः क्षत्रियाणां दुराग्रही जातः साल्वेषु नृपतिर्बहुपादातिवाहनः भ्रातर्युपरते युद्धे विष्णुना लोकजिष्णुना ब्रह्मदत्तसुते हंसे यमुनायां महात्मना कृष्णद्विडेत्य राज्ञोऽसौ रुग्म्यादीन् कुण्डिने पुरे समाजङ्कारयामास भ्रातुरा नृण्यकाङ्क्षया शिशुपालद्रुममुखैर्दन्तवक्रपुरःसरैः पराजितेषु सङ्ग्रामे जरासन्धादिषु प्रभो साल्वः प्रतिज्ञामकरोच्छृण्वतां सर्वभूभुजाम् अयादवीक्ष्मां करिष्ये पश्यन्तु मम पौरुषम् इति मूढः प्रतिज्ञाय तपसे प्राविशद्वनम् गते तस्मिन् बहून् वर्षान् प्रतीक्ष्य तदुपागमम् तदनन्तरजोमात्यैरभिषिक्तो नृपार्थिभिः तपस्तप्त्वा स नृपतिर्देवं पशुपतिं प्रभुम् आराधयामास वने पांसुमुष्टिं सकृद्ग्रसन् संवत्सरान्ते भगवान् सन्तुष्टः स उमापतिः वरेण छन्दयामास साल्वं शरणमागतम् देवासुरमनुष्याणां गन्धर्वोरगक्षसाम् अभेद्यं कामगं वव्रे स यानं वृष्णिभीषणम् तथेति गिरिशादिष्टो मयः परपुरञ्जयः पुरन्निर्माय साल्वाय प्रादात् सौभमयस्मयम् स लब्ध्वा कामगं यानन्तमोधामधुरासदम् आययौ स्वं जनपदं समग्रबलवाहनम् इदानीं राजपुत्राणां स एवोद्योगवान् नृप इति धर्मसुतः श्रीमान् श्रुत्वा तन्नारदोदितम् पार्श्वे भगवतः शौरेः शनैर्मुखमवैक्षत निशम्य तद्वासुदेवो धैर्यसारो निराकुलः किञ्चित् प्रहस्यास्तु नामेत्याह सा हि महात्मता पूजयित्वा ऋषिं सख्यक्सूनृतैर्गीर्भिरच्युतः चिराभिलषितः सोऽपि प्राप्तः साध्वित्यचिन्तयत् उग्रसेनं यदुपतिं युयुधानं च माधवः अक्रूरं कृतवर्माणमन्याश्च यदुपुङ्गवान् प्रेषयामास रक्षायै द्वारवत्याः स्वसैनिकान् श्रीशुक उवाच तथा वसति गोविन्दे शक्रप्रस्थे महात्मनि सहानुजे चैव नृपे कृतकृत्ये युधिष्ठिरे आकर्ण्यसाल्वः संक्रुद्धो दमघोषसुतं हतम् जरासन्धं च सुहृदं राजसूयं क्रतुं कृतम् ययौ द्वारावतीं साल्वो वैरं वृष्णिकृतं स्मरन् तमावसन्नन्तरिक्षे युयुधे भरतर्षभ पुरीं बभञ्जोपवनान्युद्यानानि च सर्वशः सगोपुराणि द्वाराणि प्राकाराट्टालतोलिकाः
विहायसो विमानाग्रान्निपेतुः शस्त्रवृष्टयः शैलाद्रुमाश्चाशनयः सर्पा आसारशर्कराः प्रचण्डश्चक्रवातो भूद्रजसाच्छादिता दिशः इत्यर्द्यमाना सौभेन कृष्णस्य नगरी भृशम् नाभ्यपद्यतशं राजन् त्रिपुरेण यथामही प्रद्युम्नो भगवान् वीक्ष्य मथ्यमाना निजाः प्रजाः मा भैष्टेत्यभ्यधाद्धीरो वाचः पित्रोरनुस्मरन् सात्यकिश्चारुदेष्णश्च साम्बो क्रूरः सहानुजैः हार्दिक्यो भानुविन्दश्च गदश्च शुकसारणौ अपरे च महेश्वासा रथयूथपयूथपाः निर्ययुर्दंशिता गुप्ता रथनागाश्वपत्तिभिः ततः प्रववृते युद्धं साल्वानां यदुभिः सह यथासुराणां विबुधैस्तुमुलं लोमहर्षणम् ताञ्च सौभपतेर्मायान् दिव्यास्त्रैरुग्मिणीसुतः क्षणेन नाशयामास नैशन्तम इवोष्णगुः विव्याधपञ्चविंशत्या स्वर्णपुङ्खैरयो मुखैः साल्वस्य ध्वजिनीपालं शरैः सन्नतपर्वभिः शतेनाताडयत्साल्वमेकैकेनास्य सैनिकान् विव्याधदशभिर्नेतॄन् वाहनानि त्रिभिस्त्रिभिः तदद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः दृष्ट्वा तं पूजयामासुः सर्वेस्य पुरवासिनः बहुरूपैकरूपं तद्दृश्यते न च दृश्यते मयमायाकृतं यानं दुर्विभाव्यञ्जनैरभूत् क्वचिद्भूमौ क्वचिद्व्योम्नि क्वचित् सिन्धौ क्वचिद्गिरौ अलातचक्रवद्भ्राम्यत्सौभं तद्दुरवस्थितम् यत्र यत्रोपलक्ष्येत तस्य सौभस्य सैनिकः साल्वस्ततस्ततो मुञ्चन् शरान् सात्वतयूथपाः शरैरग्न्यर्कसङ्काशैराशीविषदुरासदैः पीड्यमानपुरानीकः साल्वो मुह्यत्परैरिति साल्वानीकपशस्त्रौघैर्वृष्णिवीराभृशार्दिताः न तत्यजूरणं स्वं स्वं लोकद्वयजिगीषवः साल्वामात्योद्युमान्नाम प्रद्युम्नात् प्राक् प्रपीडितः आसाद्यगदया गुर्व्या व्याहत्य व्यनदद्बली प्रद्युम्नं गदया शीर्णवक्षस्थलमरिन्दमम् अपोवाहरणात् सूतो धर्मविद्दारुकात्मजः लब्धसंज्ञो मुहूर्तेन कार्ष्णिः सारथिमब्रवीत् असाध्विदमहो सूत यद्रणान्मेपसर्पणम् न यदूनाङ्कुले जातस्दृश्यते रणविच्युतः विना मत्क्लीबचित्तेन सूतेन प्राप्तकिल्बिषात् किन्नु वक्ष्येऽभिसङ्गम्य पितरौ रामकेशवौ युद्धाद्धर्म्यादपक्रान्तः पृष्टस्तत्रात्मना क्षमम् व्यक्तं मे कथयिष्यन्ति हसन्त्यो भ्रातृजामयः क्लैब्यं कथं गतो वीरसहान्यैः कथ्यतां मृधे धर्मं विजानतायुष्मन् कृतमेतन्मया विभो सूतः कृच्छ्रगतं रक्षेद्रथिनं सारथिं रथी एतद्विदित्वानुभवान्मयाद्यापोहितो रणात् उपसृष्टः परेणेति मूर्च्छितो गदया हतः श्रीशुक उवाच इति सूतोदितां वाणीमाकर्ण्य यदुनन्दनः पुनरात्तप्रहरणः सूतमाहरणाङ्गणे पश्य सूतद्युमानेषदंशितो धृतकार्मुकः नयमान्द्युमतः पार्श्वं वीरस्येत्याह सारथिम् आद्रवन्तं स्वसैन्यानि द्युमन्तं रुक्मिणीसुतः प्रतिहत्य रुषा विध्यन्नाराचैरष्टभिः स्मरन् चतुर्भिश्चतुरो वाहान् सूतमेकेन चाहनत् द्वाभ्यां च केतुधनुषी द्युमतोऽन्येन वै शिरः गदः सात्यकिरक्रूरः साम्बश्च शुकसारणौ वसुदेवोऽग्रसेनौ च जघ्नुः सौभपतेर्बलम्
पेतुः समुद्रे बहवः साल्वेया भिन्नकन्धराः एवं यदूनां साल्वानां निघ्नता मितरेतरम् रणन्त्रिनवरात्रं तु तुमुलं रोमहर्षणम् इन्द्रप्रस्थं गतः कृष्ण आहूतो धर्मसूनुना राजसूये निवृत्ते च शिशुपाले रणे हते अलक्षयद्दुःशकुनान् घोरान् सङ्ग्रामशंसिनः कुरुवृद्धाननुज्ञाप्य मुनीश्च ब्राह्मणैः सह अन्वीयमानः सामात्यैः पाण्डवैर्निर्ययौ पुरात् स गत्वा किञ्चिदध्वानं स्थापयित्वा पुरौकसः पृथासुताननुज्ञाप्य प्रणतानश्रुलोचनान् सुवर्णशिबिकारूढैरवरोधवधूजनैः गजाश्वरथपादातिसहस्रैरपि संवृतः अन्वीतराजकटकः प्रतस्थे पश्चिमामुखः साल्वोऽपि कुरुशार्दूलविमानेन खचारिणा अपावृत्य रणाद्राष्ट्रं स्वमेवाभ्यर्दितो ययौ गच्छमानस्य साल्वस्य साम्बोऽभिद्रुत्य पृष्ठतः साल्वामात्यं क्षेमधूर्तिं बाणैर्निन्येयमक्षयम् सेनापतिं विविन्दाख्यं साल्वस्याखिलवल्लभम् निरुध्य पथि गच्छन्तं प्रद्युम्नः प्राहरच्छरैः प्रद्युम्नेनातिविद्धोऽसौ गृहीत्वा खङ्गचर्मणि ससज्जरौग्मिणे येन तदभूद्रणमद्भुतम् मण्डलानि विचित्राणि चरतस्तस्य सङ्गरे कृपाणेन यदुश्रेष्ठः शिरः कायादपाहरत् विभ्रष्टमार्गा सा सेना हतप्रवरयूथपा विदुद्राव यथा कामं प्राणत्राणपरायणा देवोऽपि द्वारकामेत्यवेगेन गरुडध्वजः ददर्श नगरीं भग्नप्रासादाट्टालगोपुराम् विशीर्णतोरणां रुग्णतुङ्गसालप्रतोलिकाम् विध्वस्तोपवनोद्यानां प्रस्तरापूर्णदीर्घिकाम् निस्वाध्यायवषट्कारामालोक्य द्वारकापुरीम् अपृच्छत्कृतवर्माणं किमेतदिति दुर्मनाः तेनोक्तं सर्वमाकर्ण्य साल्वराजविचेष्टितम् प्रतिजज्ञे यदुपतिः शृण्वतां सर्वसात्वताम् अनुद्रुत्य तमद्यैव सौभं हत्वा दुरात्मकम् सौभन्निपात्य जलधौ प्रवेक्ष्ये द्वारकामिति सरथं शैब्यसुग्रीवमेघपुष्पबलाहकैः युक्तं बहुप्रहरणमग्रावस्थितदारुकम् आरुह्य भगवान् विष्णुर्गरुडध्वजमुत्तमम् प्रययौ सौभपदवीं मनोमारुतरंहसा तथा गत्वा सुदूरन्तमम्भोधेः कुक्षिमाश्रितम् ददर्श सौभं तन्मध्ये साल्वं च समलङ्कृतम् साल्वश्च कृष्णमालोक्य हतप्रायबलेश्वरः प्राहरत्कृष्णसूताय शक्तिं भीमान् दृढां वृधे तामापतन्तीन्नभसि महोल्कामिव रंहसा भासयन्तीन् दिशः शौरिः सायकैः शतधाच्छिनत् तञ्च षोडशभिर्बाणैर्विद्ध्वा सौभं च खेचरम् आविध्यच्छरसन्दोहैः खं सूर्य इव रश्मिभिः साल्वः शौरेस्तु दोःसव्यं सशार्गं शार्ङ्गधन्वनः बिभेदन्यपतद्हस्ताच्छार्ङ्गमासीत्तदद्भुतम् हाहाकारो महानासीद्यदूनां तत्र पश्यताम् विनद्य सौभराडुच्चैरिदमाह जनार्दनम् यत्त्वया युधि दुर्बुद्धे भ्रातरौ मे महाबलौ निहतौ हंसडिभकौ यमुनायां दुरात्मना यद्भूयो मूढनः सख्युर्भार्याप्यपहृता त्वया यच्च मन्दसभामध्ये दमघोषसुतः सखा व्यापादितः क्षत्रियाणां पश्यतां हतचेतसाम् तन्त्वाद्यनिशितैर्बाणैरपराजितमानिनम् न याम्य पुनरावृत्तिं यदि तिष्ठेर्ममाग्रतः
इति तेनोदितां वाणीमाकर्ण्यमधुसूदनः प्राहार्दितो बाणगणैः पुनरात्तशरासनः वृथा त्वं कत्थसे मन्दनयस्यास्त्यतिकौतुकम् पौरुषं दर्शय त्वन्नः शूराणां फल्गुभाषणम् इत्युक्त्वा भगवान् साल्वं गदया भीमवेगया तताडजत्रौ संरब्धः स च कम्पेवमन्नसृक् ततः साल्वः समुत्पत्य खड्गेनानकदुन्दुभेः उत्कृत्य शिर आदाय खस्थं सौभं समाविशत् ततो मुहूर्तात् प्रकृतावुपस्थितस्तत्रानुतिष्ठत् स्वजनानुसङ्गतः महानुभावस्तदबुध्यतासुरीं मायां स साल्वप्रकृतां मयोदिताम् न तत्र दैत्यन्न पितुः कलेवरं प्रबुद्ध आत्मा तदपश्यदच्युतः स्वप्ने यथा चाम्बरचारिणं रिपुं सौभस्थमालोक्य निहन्तुमुद्यतः एवं वदन्ति राजर्षे ऋषयः खेचरान्विताः यत्स्ववाचो विरुध्यन्ते तन्नूनन्ते स्मरन्ति नु क्व शोकमोहौ स्नेहो वा भयं वा येज्ञसम्भवाः क्व चाखण्डितविज्ञानज्ञानैश्वर्येश्वरोजितः यत्पादसेवार्जितयात्मविद्यया हिन्वन्त्यनाद्यात्मविपर्ययग्रहम् लभन्त आत्मीयमनन्तमैश्वरं कुतो नु मोहः परमस्य सद्गतेः इति तैरुदितां वाणीमाकर्ण्यकमलेक्षणः ससौभं हन्तुमारेभे साल्वं कुरुकुलोद्वः ततो निशातमादाय चक्रं कृष्णः सुदर्शनम् आग्नेयास्त्रेणाभिमन्त्र्य प्राहिणोत्सौभनाशनम् तन्नारायणहस्ताग्रान्मुक्तमाग्नेयमन्त्रितम् जज्ज्वाला ब्रह्मसदनं ज्वालामालातिभीषणम् ततो वैमानिकाः सर्वे ते विहाय विहायसम् सुदर्शनोष्मणा तप्ता दुद्रुवुः सर्वतो दिशम् तदर्कशतसङ्काशं सौभं भित्त्वा द्विधापुरम् भूयो नारायणकरं प्राप भूपसुदर्शनम् ततः समुद्रे न्यपतत्पुरं विच्छिन्नबन्धनम् गदापाणिर्दुराधर्षः साल्वोऽपि प्रत्यदृश्यत तां प्रेषयामास गदां कृष्णमुद्दिश्य दुर्मतिः ततो रथं दैत्यबलोपनीतं संस्थाय साल्वो बहुशस्त्रसञ्चयम् अवाकिरत् कृष्णशिरस्यनन्तैर्महायुधैश्च व्यननद्हरिर्यथा तां गदां प्रेषितां तेन छित्त्वा बाणैस्त्रिधा हरिः पाञ्चजन्यमुपाध्माय सिंहनादं व्यनीनदत् तं शस्त्रपूगैः प्रहरन्तमोजसा साल्वं शरैः शौरिरमोघविक्रमः विद्ध्वाच्छिनद्वर्मधनुः शिरोमणिं रथं च शत्रोर्गदयारुरोजः तत्कृष्णहस्तेरितया विचूर्णितं पपाततो ये गदया सहस्रधा विसृज्यतं भूतलमास्थितो गदामुद्यम्य साल्वोच्युतमभ्यगाद्रुतम् आधावतो भीमगदस्य बद्धुं भल्लेन छित्त्वाथ रथाङ्गमद्भुतम् वधाय साल्वस्य लयार्कसन्निभं बिभ्रद्बभौ सार्क इवोदयाचलः जहारतेनैव शिरः कुण्डलं किरीटयुक्तं पुरुषायितो हरिः वज्रेण वृत्रस्य यथा पुरन्दरो बभूव हाहेति वचस्तदा नृणाम् तस्मिन्निपतिते पापे सौभे चाब्धौ निपातिते देवदुन्दुभयो नेदुर्ववृषुः पुष्पवृष्टयः स्तूयमानो मुनिगणैः सूतमागधवन्दिभिः आजगामवृतः सैन्यैः पुरीं द्वारावतीं हरिः सम्प्रविश्य पुरीं रम्यां पताकाखण्डमण्डिताम् अलङ्कृतामलङ्कारैः सिक्तसंमृष्टचत्वराम् पूजितो यदुभिर्वृद्धैः पौरजानपदैस्तथा रमयं व्यष्टसाहस्रमहिषीः प्रेमविह्वलाः उवास देवकी पुत्रः सानन्दं कुरु नन्दन। श्रीशुक उवाच उपविष्टं सुधर्मायां कदाचित् क्षत्रियैर्वृतं
व्यज्ञापयद्वेत्रपाणिर्द्वास्थोऽभ्येत्य जनार्दनम् शक्रप्रस्थाद्विजः कश्चिदागत्य द्वारि तिष्ठति प्रवेशितव्यो वा देव न वेति यदुसत्तमा प्रवेशयेति कृष्णेन द्वास्थेनोक्तेन सत्वरम् प्रवेशितः प्रणम्याह ब्राह्मणः पुरुषोत्तमम् धर्मजो धार्तराष्ट्रेण मूढेनाधर्मचारिणा अक्षयैः पराजितो यातः स भार्यः सानुजो वनम् ब्राह्मणेनोदितां वाणीमित्याकर्ण्य सुदुःश्रवाम् क्रोधोद्विग्नमनास्तूर्णमुत्तस्थे हरिरासनात् सरथं दारुकानीतमारुह्य सहसत्यया महत्या सेनया सार्धं ययौ यत्र पृथासुताः वने वसन्तं राजानं ब्राह्मणैः परिवारितम् दृष्ट्वानुशोचत् सुभृशं सानुजं यदुनन्दनः व्यसनान्यनुभुक्तानि वर्णयित्वा परस्परम् उषित्वा तत्र तां रात्रिं पाण्डवैः सह केशवः हेतुवाक्यैः समाश्वास्य धर्मराजं युधिष्ठिरम् भीमसेनार्जुनौ चैव यमौ च यदुनन्दनः पाञ्चालीं द्रौपदीं साध्वीं सत्यभामासमन्वितः आश्वास्यतामनुज्ञाप्य ब्राह्मणाश्च सहस्रशः सुभद्रामभिमन्युञ्च रथमारोप्य केशवः आजगामवनाद्राजन् पुरीं द्वारवतीं प्रभुः सप्रविश्य पुरीं दिव्यां पार्थविश्लेषदुर्मनाः उवास पालयन् पृथ्वीं धर्मेणान्याश्च कालयन् एकदोपवनं राजन् जग्मुर्यदुकुमारकाः विहर्तुं साम्बप्रद्युम्न चारुभानुगदादयः क्रीडित्वा सुचिरं तत्र विचिन्वन्तः पिपासिताः जलन्निरुदके कूपे ददृशुः सत्त्वमद्भुतम् कृकलासङ्गिरिनिभं वीक्ष्य विस्मितचेतसः तस्य चोद्धरणे यत्नं चक्रुस्ते कृपयान्विताः चर्मभिस्तं तथा पाशैर्बद्ध्वा पतितमर्भकाः नाशक्नुवन् समुद्धर्तुं कृष्णायाचख्युरुत्सुकाः तत्र गत्वा रविन्दाक्षो भगवान् विश्वभावनः वीक्ष्योज्जहारवामेन तङ्करेण सलीलया स उत्तमश्लोककराभिमृष्टो विहाय सद्यः कृकलासरूपम् सन्तप्तचामीकरचारुवर्णः स्वर्गोचितालङ्करणाम्बरस्रक् भूत्वा मुकुन्दस्य पदारविन्दन्ननाममूर्धा पतितो धरण्याम् पप्रच्छ विद्वानपि तस्य कर्मजनेषु विख्यापयितुं मुकुन्दः श्रीभगवानुवाच कस्त्वं महाभागवरेण्यरूपो देवोत्तमं त्वां गणयामि नूनम् दशामिमां त्वं कतमेन कर्मणा सम्प्रापितो ह्यतदर्हः सुभद्रः आत्मानमाख्याहि विवित्सतान्नो यन्मन्यसेऽङ्गक्षममत्र वक्तुम् इति राजन् सुसम्पृष्टः कृष्णेनानन्तमूर्तिना प्रतीतः प्रणिपत्याह किरीटेनार्कवर्चसा नृग उवाच नृगो नाम नरेन्द्रोऽहमिक्ष्वाकुतनयः प्रभो दानिषु ख्यायमानेषु यदि ते कर्णमस्पृशम् किन्नु ते विदितन्नाथ सर्वभूतात्मसाक्षिणः कालेनाव्याहतदृशो वक्ष्येऽथापितवाज्ञया यावन्त्यस्य कथा भूमेर्यावन्त्यो दिवितारकाः यावन्त्यो वर्षधाराश्च तावतीरददास्मगाः पयस्विनीस्तरुणीः शीलरूपगुणोपपन्ना कपिला हेमशृङ्गाः न्यायार्जितारूप्यखुराः सवत्सादुकूलमालाभरणा ददावहम् स्वलङ्कृतेभ्यो गुणशीलवद्भ्यः सीदत्कुटुम्बेभ्यः ऋतव्रतेभ्यः तपःश्रुतब्रह्मवदान्यवद्भ्यः प्रादां युवभ्यो द्विजपुङ्गवेभ्यः गोभूहिरण्यायतनाश्वहस्तिनः कन्याः सदासीस्तिलरूप्यशय्याः
वासांसि रत्नानि परिच्छदान् रथानिष्टं च यज्ञैश्चरितं च पूर्तैः कस्यचिद्विजमुख्यस्य भ्रष्टा गौर्मम गोधने संसृष्टा विदुषा सा च मया दत्ता द्विजातये तान्नीयमानान् तत्स्वामी दृष्ट्वोवाच ममेति तम् ममेति प्रतिगृह्याह नृगो मे दत्तवानिति विप्रौ विवदमानौ मामूचतु स्वार्थसाधकौ भवान् दातापहर्तेति तच्छ्रुत्वा मे भवद्भ्रमः अनुनीतावुभौ विप्रौ धर्मकृच्छ्रङ्गतेन मे गवां लक्षं प्रगृह्णीतान् दास्याम्येषा प्रदीयताम् भवन्तावनुगृह्णीतां किङ्करस्या विजानतः समुद्धरतमां कृच्छ्रात् पतन्तन्निरये शुचौ नान्यां प्रतीच्छे वैराजन्नित्युक्त्वा स्वाम्यपाक्रमत् नान्यद्गवामप्ययुतमिच्छामीत्यपरो ययौ ततोऽहङ्कालयोगेन मृतः परममायया एतस्मिन्नन्तरे याम्यैर्दूतैर्नीतोऽयमक्षयम् यमेन पृष्टस्तत्राहं देवदेव जगत्पते त्वं पूर्वमशुभं भुङ्क्ष्वौताहो नृपते शुभम् नान्तं दानस्य धर्मस्य पश्य लोकांश्च भास्वतः पूर्वमेवाशुभं भुञ्ज इति प्राहपतेति सः तावदद्राक्षमात्मानं कृकलासं पतन् प्रभो ब्रह्मण्यस्य वदान्यस्य तव दासस्य केशव स्मृतिर्नाद्यापि विध्वस्ता तव सन्दर्शनार्थिनः देवदेव जगन्नाथ गोविन्द पुरुषोत्तम नारायण हृषीकेश पुण्यश्लोकाच्युताव्यय अनुजानीहि मां कृष्ण यातुं देवगतिं प्रभो यत्र क्वापि सतश्चेतो भूयान्मे त्वत्पदास्पदम् नमस्ते सर्वभावाय ब्रह्मणेऽनन्तशक्तये कृष्णाय वासुदेवाय गोपानां पतये नमः इत्युक्त्वा तं परिक्रम्य पादौ स्पृष्ट्वा स्वमौलिना अनुज्ञातो विमानाग्रमारुहत्पश्यतान् नृणाम् कृष्णः परिजनं प्राह भगवान् देवकीसुतः ब्रह्मण्यदेवो धर्मात्मा राजन्याननुशिक्षयन् दुर्जरं बत ब्रह्मस्वं भुक्तमग्नेर्मनागपि तेजीयसोऽपि किमुतराज्ञामीश्वरमानिनाम् नाहं हालाहलं मन्ये विषं यस्य प्रतिक्रिया ब्रह्मस्वं हि विषं प्रोक्तं नास्य प्रतिविधिर्भुवि हिनस्ति विषमत्तारमग्निरद्भिः प्रशाम्यति कुलं समूलं दहति ब्रह्मस्वारणिपावकः ब्रह्मस्वं दुरनुज्ञातं भुक्तं हन्ति त्रिपूरुषम् प्रसह्यतु बलाद्भुक्तं दशपूर्वान् दशावरान् राजानो राजलक्ष्म्याश्च नात्मपातं प्रचक्षते निरये येऽभिमन्यन्ते ब्रह्मस्वं साधुबालिशाः स्वदत्तां परदत्तां वा ब्रह्मवृत्तिं हरेत यः षष्टिवर्षसहस्राणि विष्ठायाञ्जायते कृमिः न मे ब्रह्मधनं भूयाद्यज्जग्ध्वाल्पायुषो नृपाः पराजिताश्च्युतास्थानाद्भवन्त्युद्वेजिता नृपाः विप्रङ्कृतागसमपि नैव द्रुह्यतमामकाः घ्नन्तं बहुशपन्तं वा नमस्कुरुत नित्यशः यथाहं प्रणमे विप्रान् सर्वकालं समाहितः तथा नमत यूयं च योऽन्यथा मे सदण्डभाक् ब्राह्मणार्थो ह्यपहृतो हर्तारं पातयत्यधः अजानन्तमपि ह्येनं नृगं ब्राह्मणगौरिव एवं विश्राव्य भगवान् मुकुन्दो द्वारकौकसः पावनः सर्वलोकानां विवेश निजमन्दिरम् सद्भिः समागमो राजन् कदाचिन्नाफलो भवेत् विमुक्तो नरकाद्राजा नृगः साधुसमागमात् साधूनां दर्शनं स्पर्शः कीर्तनं स्मरणं तथा
तीर्थानामिव पुण्यानां सर्वमेव हि पावनम् एतत् श्रुत्वा त्वया सन्तः सदोपास्याः परन्तप ब्रह्मस्वन्नैव हर्तव्यं यदीच्छसि पराङ्गतिम्। श्रीशुक उवाच बलभद्रः कुरुश्रेष्ठ भगवान् रथमास्थितः सुहृद्दिदृक्षुरुत्कण्ठः प्रययौ नन्दगोकुलम् परिष्वक्तश्चिरोत्कण्ठैर्गोपैर्गोपीभिरेव च रामोऽभिवाद्य पितरावाशीर्भिरभिनन्दितः चिरन्नः पाहि दाशार्हसानुगो जगदीश्वर इत्यारोप्याङ्कमालिङ्ग्यनेत्रैः शिशिचतुर्जलैः गोपवृद्धाश्च विधिवद्यविष्ठैरभिवादितः यथा वयो यथा सख्यं यथा सम्बन्धमात्मनः समुपेत्याथ गोपाला हास्यहस्तग्रहादिभिः विश्रान्तं सुखमासीनं पप्रच्छुः पर्युपासिताः पृष्टश्चाकथयत्स्वेषु प्रेमगद्गदया गिरा कृष्णे कमलपत्राक्षे सन्न्यस्ताखिलराधसः कच्चिन्नो बान्धवा राम सर्वे कुशलमासते कच्चित् स्मरथनो राम यूयन्दारसुतान्विताः दिष्ट्या कंसो हतः पापो दिष्ट्या मुक्ताः सुहृज्जनाः निहत्य निर्जित्य रिपून् दिष्ट्या दुर्गं समास्थिताः गोप्यो हसन्त्यः पप्रच्छू रामसन्दर्शनादृताः कच्चिदास्ते सुखं कृष्णः पुरस्त्रीजनवल्लभः कच्चित् स्मरति वा बन्धून् पितरं मातरं च सः अपि वा स्मरतेऽस्माकमनुसेवां महाभुजः मातरं पितरं भ्रातॄन् पतीन् पुत्रान् स्वश्रूरपि यदर्थे हिन्मदाशार्हदुस्त्यजान् स्वजनान् प्रभो तानः सद्यः परित्यज्य गतः सञ्छिन्नसौहृदः कथन्नु तादृशं स्त्रीभिर्न श्रद्धीयेत भाषितम् कथन्न गृह्णन्त्यनवस्थितात्मनो वचः कृतघ्नस्य मुधा परस्त्रियः कृष्णस्य वैचित्रकथस्य सुन्दरस्मितावलोकोच्छ्वसितस्मरातुराः किन्नस्तत्कथया गोप्यः कथाः कथयता पराः यात्यस्माभिर्विना कालो यदि तस्य तथैव नः। श्रीशुक उवाच इति प्रहसितं शौरेर्जल्पितं चानुवीक्षितं गतिं प्रेम परिष्वङ्गं स्मरन्त्यो रुरुदुस्त्रियः सङ्कर्षणस्ताः कृष्णस्य सन्देशैर्हृदयङ्गमैः सान्त्वयामास भगवान् नानानुनयकोविदः द्वौ मासौ तत्र चावात्सीन्मधुं माधवमेव च रामः क्षपासु भगवान् गोपीनां प्रतिमावहन् पूर्णचन्द्रकरामृष्टे कौमुदी गन्धवायुना यमुनोपवने रेमे सेविते स्त्रीगणैर्वृतः नेदुर्दुन्दुभयो व्योम्निव वृषुः कुसुमैर्मुदा गन्धर्वा मुनयो रामं तद्वीर्यैरीडिरे मुदा उपगीयमानचरितो वनिताभिर्हलायुधः वनेषु व्यचरत्क्षीबो माहेन्द्र इव वारणः शुभैककुण्डलो मत्तो वैजयन्त्या च मालया बिभ्रत्स्मितमुखाम्भोजं स्वेदप्रालेयभूषितम् स चाजुहाव यमुनाञ्जलक्रीडार्थमीश्वरः निजवाक्यमनादृत्य मत्त इत्यापगाम्बलः अनागतां हलाग्रेण कुपितो विचकर्षः पापे त्वं मामवज्ञाययन्नायासि मया हुता नेष्ये त्वां लाङ्गलाग्रेण शतधा कामचारिणीम् एवं निर्भर्त्सिता भीता यमुना यदुनन्दनम् उवाच चकिता वाचं पतित्वा पादयोर्नृप यमुनोवाच राम राम महाबाहो न जाने तव विक्रमम् यस्यैकांशेन विधृता जगती जगतां पते परं भावं भगवतो भगवन्मामजानतीम्
मोक्तुमर्हसि विश्वात्मन् प्रपन्नां भक्तवत्सल। ततो व्यमुञ्चत्करुणो याचितो यमुनां बलः विजगाह जलं स्त्रीभिः करेणुभिरिवे भराट्। कामं विहृत्य सलिलादुत्तीर्णा यासिताम्बरे भूषणानि विचित्राणि ददौ कान्तिमतीं स्रजम्। वसित्वा वाससी नीले मालामाबध्य काञ्चनीम् रेजे स्वलङ्कृतस्ताभिर्माहेन्द्र इव वारणः। अद्यापि दृश्यते राजन् यमुना कृष्टवर्त्मना बलस्यानन्तवीर्यस्य वीर्यं सूचयतीव हि। एवं सर्वा निशा याता एकेव रमतो व्रजे रामस्याक्षिप्तचित्तस्य माधुर्यैर्व्रजयोषिताम्। राजोवाच भूयोऽहं श्रोतुमिच्छामि रामस्याद्भुतकर्मणः अनन्तस्याप्रमेयस्य यदन्यत् कृतवान् प्रभुः। श्रीशुक उवाच नरकस्य सखा कश्चिद्विविदो नाम वानरः सुग्रीवसचिवः सोऽथ भ्राता मैन्दस्य वीर्यवान्। सख्युः सोपचितिं कुर्वन् वानरो राष्ट्रविप्लवम् पुरग्रामाकराङ्घोषानदहद्वह्निमुत्सृजन्। क्वचित् सशैलानुत्पाट्य तैर्देशान् समचूर्णयत् आनर्तान् सुतरामेत्य यत्रास्ते शत्रुहा हरिः। क्वचित् समुद्रमध्यस्थो दोर्भ्यामुद्धृत्य तज्जलम् देशान्नागायुतप्राणो वेलाकूलानमज्जयत्। आश्रमान् ऋषिमुख्यानां कृत्वा भग्नवनस्पतीन् अदूषयच्छकृन्मूत्रैरग्नीन् वैतानिकान् खलः। पुरुषान् योषितो दृप्तः क्ष्माभृद्रोणीगुहासु सः निक्षिप्य चाप्यधाच्छृङ्गैः पेशस्कारीव कीटकम्। तन्देशं विप्रकुर्वन् वै धर्षयंश्च कुलस्त्रियः श्रुत्वा सुललितं गीतं गिरिं रैवतकं ययौ। तत्रापश्यद्यदुपतिं रामं पुष्करमालिनं सुदर्शनीयसर्वाङ्गं ललनायूथमध्यगम्। गायन्तं वारुणीं पीत्वा मदविह्वललोचनं विभ्राजमानं वपुषा प्रभिन्नमिव वारणम्। दुष्टः शाखामृगः शाखामारूढः कम्पयन् द्रुमान् चक्रे किल किला शब्दमात्मानं सम्प्रदर्शयन्। तस्य धार्ष्ट्यं कपेर्वीक्ष्य तरुण्यो जातिचापलम् हास्यप्रिया विजहसुर्बलदेवपरिग्रहाः। ताहेलयामास कपिर्भ्रूक्षेपैः सम्मुखादिभिः सन्दर्शयन् गुदन्तासां रामस्य च निरीक्षतः। तङ्ग्राव्णाप्राहरत्क्रुद्धो बलः प्रहरतां वरः स वञ्चयित्वा ग्रावाणं मदिराकलशं कपिः गृहीत्वा हेलयामास धूर्तस्तं कोपयन् भृशम्। भृशन्निर्भिद्य कलशं वासांस्यास्फालयद्बलात् कदर्थीकृत्य बलवान् विप्रचक्रे बलोद्धतः। तस्याप्यविनयन् दृष्ट्वा देशांश्च तदुपद्रुतान् क्रुद्धो मुसलमादत्तहलञ्चारिजिघांसया विविदोऽपि महावीर्यः शैलमुत्पाट्य पाणिना अभ्येत्य तरसा तेन बलं मूर्धन्यताडयत्। तन्तुसङ्कर्षणो मूर्ध्नि पतन्तमचलं मृषा प्रतिजग्राह भगवान् मुसलेनाहनच्च तम्। मुसलाहतमस्तिष्को विरेजे रक्तधारया गिरिर्यथा गैरिकया प्रहारन्नान्वचिन्तयत्। पुनरन्यं समुत्पाट्य कृत्वा निष्पत्रमोजसा तेनाहनत्सु संक्रुद्धस्तं बलः शतधारुजत्। ततोऽन्यमुत्पाट्य जघ्ने तञ्चापि शतधाच्छिनत्। एवं युध्यन् भगवता भग्ने भग्ने पुनः पुनः आकृष्य सर्वतो वृक्षान् निर्वृक्षमकरोद्वनम्। ततो मुञ्चच्छिलावर्षं बलस्योपर्यमर्षितः तत्सर्वं चूर्णयामास लीलया मुसलायुधः।
सबाहूतालसङ्काशौ मुष्टीकृत्य कपीश्वरः आसाद्य रोहिणीपुत्रं दोर्भ्यां वक्षस्यरूरुजत् यादवेन्द्रोऽपि तं दोर्भ्यां त्यक्त्वा मुसललाङ्गलौ जत्रावताडयत्क्रुद्धः सोपतद्रुधिरं वमन् चकम्पे तेन पतता सकण्टकवनस्पतिः पर्वतो नृपशार्दूलवायुना नौरिवाम्भसि जयशब्दो नमः शब्दः साधु साध्विति चाम्बरे सुरसिद्धमुनीन्द्राणामासीत् कुसुमवर्षिणाम् एवं निहत्य विविधं जगद्व्यतिकरावहम् संस्तूयमानो भगवान् जनैः स्वपुरमाविशत्